श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तरितराणि तृणाय मेनेऽस्मद्गुरोः भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। अस्मद्गुरुभ्यो नमः, अस्मत्परमगुरुभ्यो नमः, अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। श्रियः कान्तो वरगुणगणैकास्पदवपुः हताशेषावद्यः परमखपदो वाङ्मनसयोः अभूमिर्भूमिर्यो न तजनदृशामादिपुरुषो मनस्तत्पादाब्जेः परिचरणसक्तं भवतु मे। प्रणम्य शिरसाचार्योस्तदादिष्टेन वर्त्मना ब्रह्मसूत्रपदान्तस्थवेदान्तार्थः प्रकाश्यते। श्रीमद्वेदान्तदीपे तृतीयः साधनाध्यायः, तत्र चतुर्थः अङ्गपादः। तत्र प्रथमम् अधिकरणं पुरुषार्थाधिकरणं, तस्य अनुवर्तनवर्गः तृतीयो वर्गः। क्रमप्राप्तम् 11 सूत्रम्। विभागशतवत् इति। इतः प्राक्तने सूत्रे असार्वत्रिकी इत्यकारके सूत्रे यदेव विद्यया करोति इत्याकारकं वाक्यं सार्वत्रिकं वाक्यं नास्ति, केवलम् उद्गीत विद्यायाः कृते एव सम्बद्धं वाक्यं तत्। अतः तत्र यच्छब्देन प्रसिद्धवत् निर्देशः उच्यते। यदेव विद्यया करोति तदेव वीर्यवत्तरं भवति इत्येव तत्र अन्वयोऽपि। यद्यत् करोति तद्विद्यया इत्येवं रूपेण अन्वयोऽपि नास्ति। विद्यया क्रियमाणं यद्वर्तते तत् अन्यतः अवगतं, नाम अन्यप्रमाणात्। तत्रैव सन्निहितं वाक्यं किमिति? यमुद्गीतमुपासीता इति। उद्गीतमुपासीता इत्याकारकं सन्निहितं वाक्यं। तद्वाक्ये उद्गीतविद्या एव उच्यते। यदेव विद्यया करोति इति चेत् यदेव उद्गीतविद्यया करोति तत् कर्म वीर्यवत्तरं भवति। अतः कर्माङ्गविद्या या वर्तते उद्गीतविद्या, ताम् उद्गीतविद्यां सम्यक् अधिगम्य तत्कर्म अनुतिष्ठति चेत् तदानीं तत् वीर्यवत्तरं भवति इति। तत्रैव अन्यस्मादवगतस्य, अन्यतो अवगतस्य, अन्यवाक्यात् अवगतस्य इत्यस्य कृते सन्निहितं समीपे एव विद्यमानम् उद्गीतमुपासीता इत्याकारकं वाक्यमेव उद्गीतविद्यामेव वदति। तां विद्यां तया विद्यया उद्गीतविद्यया इत्यर्थः। उद्गीतविद्यया करोति चेत् तत् वीर्यवत्तरं भवति इत्यन्वयः। अतः इदं शासनं वाक्यं यदेव विद्यया करोति इत्याकारकं वाक्यं सार्वत्रिकं नास्ति, उद्गीतविद्यासम्बन्धी एव वाक्यं, सम्बद्धमेव वाक्यं। तदग्रे विभागशतवत् तं विद्याकर्मणि समन्वारभेते इत्यत्र विद्या च स्वस्मै फलाय। पश्यन्तु, वाक्य विषयद्वयं वर्तते। विद्याकर्मणि समन्वारभेते द्विवचनं, विद्या एवञ्च कर्म। एतयोः द्वयोः अपि सम्यक् आरम्भः, उत्तमक्रमेण आरम्भः। तत्र विद्या कर्मणि समन्वारभेते एवञ्च विद्या एवञ्च कर्म अभूत्।
विद्या च स्वस्मै फलाय कर्म च स्वस्मै फलाय अन्वारभेते इति विभागः द्रष्टव्यः। तत्र विद्याकर्मणीति द्वयमपि सहैव उक्तं। तत्र विद्या समन्वारभेते एवञ्च कर्म समन्वारभेते इति विभागः। विद्यायाः आरम्भः विद्याफलाय एवञ्च कर्मणः आरम्भः कर्मफलाय इत्यर्थः। विद्याकर्मणोः यतः विद्याकर्मणोः अभिन्नफलत्वमुक्तं शतवत् यथा क्षेत्ररत्नविक्रयिणं शतद्वयमन्वेति इत्युच्यते। कथम् इति चेत् तत्कृते एकं दृष्टान्तं वदति। भिन्नभिन्नरीत्या एव अन्वयो भवति। कथम् इति चेत् विद्या एवञ्च कर्म भिन्नं भिन्नं। विद्या विद्याफलाय भवति, कर्म कर्मफलाय भवति। कथमिति चेत् शतवत् इति वदति। कुथं शतवति इति चेत् शतस्य यथा अन्वयः तथा। कुत्र शतद्वयमन्वेति इत्याकारकं वाक्यं। किं वाक्यं तत्? क्षेत्ररत्नविक्रयिणं शतद्वयमन्वेति। क्षेत्रम् एवञ्च रत्नं तयोः द्वयोः अपि विक्रयणं। तत्र शतद्वयस्य अन्वयः। क्षेत्रविक्रयणे शतस्य अन्वयः, रत्नविक्रयणे शतस्य अन्वयः इति पृथक् पृथक् एव खलु अन्वयः तत्रापि। क्षेत्रार्थं शतं रत्नार्थं शतम् इति विभागः यथा अवगम्यते तथा विभागः अत्रापि ग्राह्यः। अतः विद्या या वर्तते सा विद्या एवञ्च कर्म। विद्या विद्याफलाय भवति, कर्म कर्मफलाय भवति। परन्तु विद्या अंगभूता केवलमत्र। कुत्र? एतस्मिन् नाम उद्गीत उपासने। तदन्यत्र सर्वत्रापि कर्मणः कर्मफलं भवति, विद्यायाः विद्याफलं भवति। कर्मणः किं फलं? स्वर्गादिकं यत् तत्र प्रोक्तं तत् फलम्। एवञ्च विद्यायाः किं फलम् इति चेत् मोक्षः, तत् फलम्। अतः कर्म इत्याकारकं कर्मफलाय भवति, विद्या इत्याकारिका विद्याफलाय भवति। अतः विद्यायाः आरम्भः अपि भवति, कर्मणः आरम्भोऽपि भवति। अनयोः द्वयोः अपि एकफलत्वम् इत्येवं रूपेण न अन्वेतव्यम्। अतः दर्शयन्ति इत्यत्र विद्या च स्वस्मै फलाय इति यतः विद्याकर्मणोः द्वयोः अपि अभिन्नफलत्वमुक्तं शतवत्। पूर्वस्मिन् सूत्रे विद्याकर्मणोः एकस्मिन् पुरुषे साहित्यं च विद्यायाः कर्माङ्गत्वे सत्येव भवति इति उक्तं। कुत्र? विद्या कर्मणि समन्वारभेते इत्युक्तं। विद्याकर्मणोः एकस्मिन् पुरुषे अन्वयः। एकस्मिन् पुरुषे अन्वयः इति चेत् तदा किं भवति? तदानीं कर्मणः कृते एतद् अङ्गं भवति चेदेव एतद् भवति। विद्याङ्गककर्म इति भवति चेत् एव भवति इत्युक्तम्। इदानीं तत्कृते प्रत्युत्तरं वदति। तत्र विद्याकर्मणि समन्वारभेदे इत्यस्ति। तयोः द्वयोः साहित्यमपि वर्तते, एकस्मिन् पुरुषे एव वर्तते। एक एव एषः अनुष्ठानमपि करोति, परन्तु विद्यायाः कृते फलं भिन्नं भवति, कर्मणः कृते अपि एकं फलं भिन्नं भवति। यतः विद्याकर्मणोः अभिन्नफलत्वमुक्तम्। इदानीं तद् अभिन्नफलत्वं नास्ति। उभयमपि भिन्नभिन्नरूपेण अन्वयं प्राप्नोति। अतः यथा क्षेत्ररत्नविक्रयणं शतद्वयमन्वेति इत्युक्ते क्षेत्रार्थं शतम् एवञ्च रत्नार्थं शतम् इत्येवं रूपेण विभागो भवति। तद्वत् अनयोः द्वयोः अपि विभागः। विद्या स्वस्मै फलाय भवति, कर्म च स्वस्मै फलाय अन्वारभेते इत्यर्थः। नाम उभयोः अपि आरम्भो अस्ति। तस्य कृते एकं फलम्, एतस्य कृते तु अपरं फलम् इत्येवं रूपेणैव आरम्भः इति अन्वयः। अतः साहित्यं वर्तते इति कृत्वा तयोः द्वयोः अपि अङ्गाङ्गिभावदृष्ट्या तदानीं कर्मणः विद्यायाः कर्माङ्गत्वे एव एतयोः द्वयोः साहित्यं भवति इत्येवं रूपेण वक्तव्यं न भवति इत्यर्थः। भिन्नफलत्वात् इति।
एवम् अध्ययनमात्रवतः एवञ्च वेदमधीत्य इति अध्ययनमात्रवतः एव कर्मविधानात् अनेन विद्यायाः न कर्माङ्गत्वमवगतम् तत्र अध्ययनस्य तद्वतो विधानम् इत्यत्र तत्रैव खलु तत् वाक्यम् आचार्यकुलाद्वेदमधीत्य अभिसमावृत्य यथाविधानं गुरोः कर्मादिशेषेण अभिसमावृत्य कुटुम्बे इत्यत्र अध्ययनवतः एव कर्माणि विदधत् अध्ययनं येन कृतं तत्कृते एव कर्मविधानं भवति अध्ययनञ्च अर्थावबोधपर्यन्तमपि अध्ययनमेव अतः तद् अवगच्छति चेदेव खलु करोति अवगमनम् इत्याकारकं करोति इत्याकारककर्मणः कृते अङ्गमेव भवति पूर्वमेव भवति अतः ज्ञात्वा कुर्वीत इति विद्यमानत्वात् ज्ञानम् इत्याकारकं कर्मणः अङ्गं भवति इत्येवं रूपेण एकः आक्षेपः कृतः आसीत् खलु तत्कृते इदानीं वदति अध्ययनमात्रवतः इति वेदमधीत्य इति अध्ययनमात्रवतः एव कर्मविधानात् अध्ययनमात्रवतः एव कर्मविधानम् अध्ययनं येन कृतं स एव कर्म करोति परन्तु अनेन विद्यायाः न कर्माङ्गत्वम् अवगतम् अनेन विद्या कर्मणः अङ्गं भवति इत्येतत्तु न अवगतं भवति कथम् इति चेत् वक्ति अध्ययनविधिः आधानवत् नियमवत् अक्षरराशिग्रहणमात्रे पर्यवस्यति अध्ययनम् इत्याकारकम् अर्थावबोधपर्यन्तं वेदनं ज्ञात्वा पूर्णरूपेण अर्थावबोधपर्यन्तम् इति नास्ति वेदमित्याकारकम् अध्ययनमित्याकारकम् अक्षरराशिग्रहणमात्रे पर्यवस्यति अर्थावबोधः कथम् इति चेत् अध्ययनम् अक्षरराशिग्रहणम् अभूत् अनन्तरं च एतस्य कृते जिज्ञासा उदेति तदानीमेव गच्छति अन्यथा तु अध्ययनमिति तु अक्षरराशिग्रहणे मात्र एव पूर्णं भवति एतदेव अस्माकं विशिष्टाद्वैतिनाम् अप्रतिमः सिद्धान्तः अतः तत् स्पष्टयन्ति अक्षरराशिग्रहणमात्रे पर्यवस्यति गृहीतस्य स्वाध्यायः कृतः अक्षरराशिग्रहणं कृतं तस्य किमपि फलं तु भवेदेव खलु अतः स्वाध्यायस्य फलवदर्थावबोधित्वदर्शनात् तन्निर्णयफलमीमांसाश्रवणे अधीतवेदः पुरुषः स्वयमेव प्रवर्तते अध्ययनं येन कृतं नाम अक्षरराशिग्रहणं येन कृतं तत्कृते स्वतः एव अध्ययनम् इत्याकारकमभूत् स्वाध्यायः जातः सः अर्थावबोधी एव भवेत् अतः अर्थ अवगमने एषः स्वतः एव तं निर्णयफलाय एतद्वाक्येन यदुक्तं तदर्थं ज्ञात्वा तस्य कृते एतदेव फलम् एतत् साधनम् अनेन एतदेव फलम् एतस्य कृते इत्याकारकम् अवगन्तुं मीमांसाश्रवणे स्वयमेव प्रवर्तते तत्र विधिवाक्यस्य आवश्यकतापि नास्ति अध्ययनं कुर्वीत इत्यत्र अक्षरराशिग्रहणस्य विषये एव विधिः अर्थावबोधः तु तत्कृते स्वतः एव भवति फलविषयकजिज्ञासया स्वतः एव अर्थावबोधे अर्थ अवगमने प्रवृत्तो भवति मीमांसाश्रवणे प्रवृत्तो भवति जानाति अतः अध्ययनमित्याकारकं तु अक्षरराशिग्रहणमात्र पर्यन्तमेव न तु अर्थावबोधिपर्यन्तम् अतः ज्ञात्वा कुर्वीत इत्येतस्मिन् विषये ज्ञानम् इत्याकारकम् अर्थावबोधपर्यन्तं भूत्वा तत्कृते अङ्गं भवति इति वक्तुं न शक्यते तत्तादृशं विधानं श्रुतिवाक्यमपि न करोति आचार्यकुलाद्वेदमधीत्य इति चेत् वेदस्य अर्थावबोधिपर्यन्तम् अवगमनं कृत्वा करोति इति न करणार्थम् अर्थावबोधः अपेक्षितः अध्ययनमित्याकारकं तत्र अङ्गरूपेण यत् प्रोक्तं तत्तु अक्षरराशिग्रहणमात्रपर्यन्तम् एव अतः स्पष्टयन्ति अनेन विद्या कर्माङ्गं भवति इति वक्तुं न शक्यते
फलावदर्थावबोधित्वदर्शनात् तन्निर्णयफलमीमांसाश्रवणे अधीतवेदः पुरुषः स्वयमेव प्रवर्तते। अर्थावबोधपर्यन्तत्वेऽपि अर्थज्ञानात् अर्थान्तरभूता स्मृतिप्रत्ययावृत्तिरूपा विद्यात् उपासीता इति शास्त्रविहिता विद्या न कर्माङ्गम्। यत् अर्थावबोधपर्यन्तम् इति स्वीक्रियते चेदपि यत् तत्र स्मृतिप्रत्ययावृत्तिरूपा तत्र विद्या इत्याकारिका का इति चेत् तत्र उच्यमाना विद्या कीदृशी? कर्म उपासनादिषु अधीत्य विद्यात् इत्येवं रूपेण उच्यते खलु। सा विद्या विद्यात् इत्यत्र उच्यमाना विद्या केवलम् अर्थावबोधपर्यन्तरूपा नास्ति, अपि तु स्मृतेः प्रत्यावर्तनरूपा, नाम अभ्यासरूपा, नाम परमपुरुषस्य ध्यानं निरन्तर अनुसन्धानरूपमेव तत्र उच्यमानम्। तत्तादृशी विद्या एव तत्र उच्यते उपासनादिषु, न तु एतादृश अर्थावबोधपर्यन्तत्वरूपं केवलम् अर्थज्ञानं। यथा व्याकरणादि अथवा साहित्यादि शास्त्रेषु अर्थस्य अवगमनम् इत्याकारकं केवलं तत्पदस्य तदर्थः इत्येवं रूपेण अवबोधनम्। अत्र तु उपासनाकाण्डे या विद्या विधीयते विद्यात् उपासीता वेदा इत्येवं रूपेण तत्र सर्वत्रापि उच्यमाना विद्या केवलम् अर्थ अवबोधरूपा नास्ति, स्मृतिप्रत्यायनरूपा सा। वारं वारं तस्य परमपुरुषस्य निरन्तर अनुसन्धानरूपा विद्या सा। अतः सा विद्या तु कर्मणः कदापि अङ्गं भवति इत्येवं रूपेण वक्तुमेव न शक्यते। अत्र विद्या इति चेत् अर्थावबोधरूपा विद्या एका, स्मृतिप्रत्यायनरूपा विद्या एका, नाम ध्यानरूपा विद्या एका। परन्तु अत्र उच्यमाना विद्या तु ध्यानरूपा विद्या। अतः यदेव विद्यया करोति इत्यत्रापि कदाचित् वदन्ति चेत् ज्ञानेन करोति इति वदन्ति चेत् केवलमपि अर्थावबोधरूपा विद्या एव सा, तदेव स्वीक्रियते, न तु स्मृतिप्रत्यायनरूपा विद्या। अतः स्मृतिप्रत्यायनरूपा विद्या तु कर्माङ्गरूपेण भवति इति वक्तुं न शक्यते। स्मृतिप्रत्यायनरूपविद्यायास्तु निरन्तर अनुसन्धानरूपविद्यायास्तु विद्या तु ब्रह्मविद्या। तत्तादृशविद्यायाः कृते तु कर्मैव अङ्गं भवति, न तु विद्या एषा कर्मणः कृते अङ्गं भवति इत्यभिप्रायः। अतः स्मृतिप्रत्यय आवृत्तिरूपा एव अत्र विद्यात् वेदा उपासीता इति शास्त्रविद्या विद्या भवति, उक्ता शास्त्रविहिता विद्या भवति। सा विद्या तु न कर्माङ्गम् इत्यर्थः। ध्यानं तु तत्र कर्मणः अङ्गं भवति इत्येवं रूपेण उपपादनं तु न शक्यमेव, तत्तु तत्र प्रोक्तमपि न इत्यभिप्रायः। न कुर्वन्नेवेह कर्माणि इति तु उक्तं खलु जिजीविषयच्छतकं समाः इति। ध्यानमेव निरन्तरं कुर्वीत इति तु नोक्तं खलु। अतः ब्रह्मविदाम् आयुषः कर्मणि नियमो दृश्यते। ब्रह्मविदाम् आयुषः कर्मणि नाम ब्रह्मविदाम् आयुष्यं यावद्वर्तते तावत्पर्यन्तमपि तैः कर्म इत्याकारकं कर्तव्यमेव। तदेव गीतायामपि उच्यते। यदि कदाचित् एतस्य कृते कर्मणा किमपि अपेक्षादिकं नास्ति, तथापि लोकसङ्ग्रहमेवार्थं सम्पश्यन् कर्तुमर्हसि। यदि भवान् न करोति, ब्रह्मविद् भूत्वापि कर्मानुष्ठानं न करोति इत्येवं रूपेण लोके अपवादः भवति। अपवादो भवति वा तत्तु भवतु नाम, परन्तु लोके जनाः शिक्षिताः न भवन्ति। अतः वा शिक्षार्थं वा लोकशिक्षार्थं वा त्वया तो ब्रह्मविद् अग्रेसरेणापि
कर्मानुष्ठानन्तु यावदायुषं कर्तव्यमेव इति तत्र ब्रह्मविदाम् आयुषः कर्मणि नियमो दृश्यते इत्येवं रूपेण यत् तत् उपपादितं तत् न संभवति अविशेषात् विदुष एव इति विशेषाभावात् कुर्वन्नेवेह कर्माणि जिजीविषेत् शतकं समाः इत्युक्तं शतवर्षपर्यन्तं कर्तव्यमिति तो ब्रह्मविदामेव इति तत्र विशेषविधानं तु नास्ति ब्रह्मविदाम् आयुषः इति तु नास्ति सर्वैः अपि सामान्यैः पूर्णरूपेण तत् कर्तव्यं ब्रह्मविदग्रेसरैः कर्तव्यम् इत्येवं रूपेण तु नास्ति किमिति अविदुषो अविशेषात् विदुष एव इति विशेषाभावात् विदुष एव इति तत्र विशेषो नास्ति सर्वेषां कृते अस्ति सामान्यनियमः अयं किमिति अविदुषो न स्यात् विदुषस्तु किमर्थं चेत् विदुषस्तु आप्रयाणात् उपासनावृत्तिदर्शनात् अर्थस्वभावात् विदुष एव इति अभिप्रायः विदुषः तु तत्कृते तु आप्रयाणम् उपासनम् इत्येवं रूपेण वर्तते आप्रयाणम् इति चेत् सम्पूर्णरूपेण यावदायुषम् इत्येव अर्थः यावदायुषं किं प्रोक्तं विदुषः कृते ब्रह्मविदग्रेसरः चेत् तेन ध्यानं कर्तव्यम् उपासनं कर्तव्यं निरन्तरं भगवदनुसन्धानं कर्तव्यं तत् कियत्पर्यन्तमिति चेत् आप्रयाणात् यावत्पर्यन्तम् एतस्मात् शरीरात् विमोकः न भवति तावत्पर्यन्तमपि अनेन अनुष्ठेयम् इत्येवं रूपेण प्रोक्तम् उपासना अनुवृत्तिदर्शनात् अर्थस्वभावात् अत्र विदुष एव इति अभिप्रायः इति अनेन ज्ञायते एवं तर्हि तत्र ईशावास्यमिदं सर्वं यत्किञ्च जगत्यां जगत् तेन त्यक्तेन भुञ्जीथा मा गृधः कस्य स्विद्धनम् अत्र ईशावास्यम् इदं सर्वम् इत्याकारक ब्रह्मविद्याप्रकरणमिदं ब्रह्मविद्याप्रकरणे कुर्वन्नेवेह कर्माणि इत्येवं रूपेण यदुच्यते तत्कर्मणः स्तुतिः कर्मणः सतत अनुसन्धानम् अनुष्ठानम् इत्याकारकं यदुच्यते तत् कर्मणः सतत अनुष्ठानार्थं विधानं नास्ति विद्यायाः स्तुत्यर्थमेव अत्र कर्मणः निरन्तर अनुष्ठानम् उच्यते कर्मानुष्ठानेन किं भवति इति चेत् विद्यास्तुता भवति नाम ब्रह्मविदग्रेसरः सतत परमपुरुष अनुसन्धाता नित्यनैमित्तिकप्रायश्चित्तादिकम् अनुतिष्ठति इति चेत् तेन तदनुष्ठानेन तदीय ब्रह्मविद्या ब्रह्मवेतृत्वं ज्ञानम् इत्याकारकं यद्वर्तते तदेव स्तुतं भवति एतावान् ब्रह्मविदग्रेसरः परमपुरुष अनुसन्धाता तपस्वी सतत परमपुरुष अनुसन्धाता ओजस्वी तथापि एषः निरन्तरं कर्मानुष्ठानं करोति इति तत्कर्मानुष्ठानेन सा विद्या स्तुता भवति लोकेपि एवमेव खलु विद्वान् कश्चित् योग्यः किञ्चित् उत्तमं कार्यं करोति चेत् तत्र कर्मणः तत्र विधानम् इत्येवं रूपेण नास्ति तदीय विद्वत्ता या वर्तते सा तत्र प्रकाशिता भवति नाम स्तुता भवति कर्मणा विद्या स्तुता भवति इत्यर्थः एवम् अत्रापि ईशावास्यमिदं सर्वम् इत्याकारकं तु वासुदेव विद्या तत्र उच्यते वसति सर्वं स्वस्मिन् अधिवासयति सर्वत्रापि परमपुरुषस्य व्याप्य वृत्तित्वोपपादनार्थं विद्यमाना सा विद्या ईशावास्यम् इत्याकारिका विद्यायां कर्मणः उपपादनम् इत्याकारकं विद्यास्तुतये भवति इत्यर्थः
अनेन विद्यायाः कृते एव इदं निरन्तर अनुसन्धानरूपं निरन्तर अनुष्ठानरूपं कर्मापि स्तुतिरूपा भवति। तत्कृते एतत् किं वक्तव्यं, किञ्चित् प्रकाशम् अधिकादधिकम् आनयति इत्यर्थः इत्यभिप्रायः। अतः तत् स्पष्टयति। कुर्वन्नेवेह कर्माणि इति ब्रह्मविदाम् आयुषानि स्तुतये अनुमतिर्वा वा शब्दः अवधारणे अनुमतिर्वा अनुमतिरेव स्तुतये अनुमतिरेव ईशावास्य विदं सर्वम् इति विद्याप्रकरणे एव एतदायाति। कुर्वन्नेवेह कर्माणि इति विद्यास्तुतये कर्मानुमतिरुच्यते। कर्मानुमत्या कर्मानुष्ठानेन निरन्तर अनुष्ठानेन तदीया विद्या एव तत्र स्तुता भवति इत्यभिप्रायः। कथं वदति, विद्यामाहात्म्यात् सर्वदा कर्माणि कुर्वन्नपि तैः न लिप्यते। विद्यायाः माहात्म्यात् एतस्य विद्यायाः महिमा एतादृशी, ब्रह्मविद् महिमा, ब्रह्मवेतृत्वस्य महिमा, परमपुरुषस्य निरन्तर अनुसन्धानस्य महिमा, सः किमपि कर्म अनुतिष्ठति चेदपि तेन कर्मणा सः लिप्तो न भवति। किमर्थमिति चेत् विद्यामाहात्म्यात् क्रियमाणं कर्म अपि फलाभिसन्धिरहितमेव अनुतिष्ठति, फलाभिसन्धिरहितमनुतिष्ठति। अतः तत्कर्म लेपकं न भवति, लिप्तं न भवति। नाम अन्य फल अनुसन्धानार्थं लौकिक पारलौकिकादि विविध फल भोगार्थं पुनः पुनः जनन मरण रूप संसार आवृत्ति कारकं तत्कारणकम् एतत् न भवितुमेव अर्हति इत्यभिप्रायः। अतः स्पष्टयति, सर्वदा कर्माणि कुर्वन्नपि न लिप्यते इति हि विद्या स्तुता भवति। तत् कथं ज्ञायते? वाक्यशेषे तत्रैव ईशावास्य उच्यते न कर्म लिप्यते नरे। तस्मिन् नरे पुरुषे कर्मणः लेपो न भवति। कथं कर्म लेपो न भवति? कर्म करोति चेदपि इति चेत् विद्यामाहात्म्यात् एषः फलाभिसन्धिरहितं करोति, किञ्च विनियोगपृथक्त्वन्यायेन परमपुरुषप्रापकरूपेणैव कर्मानुष्ठानमपि करोति इत्यर्थः। नाम भगवदनुसन्धानरूपमेव कर्म अनुतिष्ठति, भगवत्प्राप्तिसाधनरूपेणैव करोति, न तु फलान्तरसाधनरूपेण करोति। अतः तत्कर्म एतस्य कृते लेपकं न भवति इत्यभिप्रायः। अतः कर्मानुष्ठानम् इत्याकारकं सततम् अनुष्ठेयम् इत्याकारकं यद्वर्तते तत् ब्रह्मविदग्रेसराणां कृते विद्यास्तुतये एव भवति, न तु विद्यायाः कृते, न तु कर्मणः कृते विद्या अंगत्वबोधकरूपेण भवति इत्यर्थः इति। कामकारेण चैके तत्र मुख्यत्वं दर्शितम्, अत्र गौणत्वं दर्शयति। एवम् अत्र तु कर्म अङ्गमेव भवति, विद्या एव अङ्गी भवति, प्रधाना भवति इत्यभिप्रायः। अतः कर्माङ्गकविद्यया एव पुरुषार्थः, परमपुरुषार्थः भगवत्प्राप्तिः, न तु विद्यांगकर्मणा इत्यर्थः इति। कामकारेण च एके शाखिनः कामकारेण च विद्यानिष्ठस्य गार्हस्थ्यत्यागम् अधीयते। किं प्रजया करिष्यामो येषां नोयमात्मायं लोकः इति गार्हस्थ्यकर्मत्यागं ब्रुवद्वाक्यं विद्या प्रधानम् इति दर्शयति। एके शाखिनः कामकारेण च यद् विद्यानिष्ठस्य गार्हस्थ्यत्यागं, विद्यानिष्ठो भवति चेत् विद्यायां निष्ठः विद्यमानः नाम ब्रह्मविद्यायां निःशेषेण स्थितः परमपुरुषानुसन्धाने रतः, तदानीं तु गार्हस्थ्यं यद्वर्तते तत् अन्यान्यफलकारकमेव भवति खलु। अतः तत् परित्यजति। किमिति तद्वदति, किं प्रजया करिष्यामः
येषां नोयमात्मायं लोकः प्रजया वयं किं करिष्यामः प्रजा आयाति इति चेत् तेन तया प्रजया अस्मत्कृते कोऽपि लाभो नास्ति नाम अस्मत्कृते इति चेत् आत्मप्राप्तये किमपि तेन लाभो नास्ति पुनः संसारचक्राय एव भवति अतः एतत् अस्मत्कृते अयमात्मा यो वर्तते तत्कृते अयं लोकः न एषः लोकः आत्मकल्याणाय तु कदापि न अपि तु भोगाय एव भवति अपि तु कर्मान्तरभोगाय एव भवति अतः गार्हस्थ्य त्याग कर्मत्यागं ब्रुवद्वाक्यं प्रजया किं करिष्यामः अतः तत् परित्यजामः नाम उत्तमाश्रमं स्वीकुर्मः इत्यर्थः तत् स्वीकृत्य तत्र गच्छन्तु एवं रूपेण एतद् वाक्यं वदति तदानीम् अनेन किं ज्ञायते विद्या प्रधाना इत्येव खलु ज्ञायते अतः स्पष्टयन्ति एके शाखिनः विद्यायाः प्राधान्यं कर्मानुष्ठान प्रधान गृहस्थ आश्रमस्य परित्यागं दर्शयति पश्यन्तु कर्मानुष्ठानमेव प्रधानं चेत् तत् उत्तमाश्रमं परित्यज्य अत्र तिष्ठतु इत्येवं रूपेण कथयति एवं तु न वदति अतः एके शाखिनः एतदाधारेणापि वयं विद्यायाः प्राधान्यम् अवगन्तुं शक्नुमः अतः कर्मैव विद्यायाः अङ्गं भवति न तु विद्यायाः कृते कर्म तु विद्यायाः कृते कर्मैव विद्यायाः अङ्गं भवति न तु कर्मणः कृते विद्या अङ्गं भवति इत्यभिप्रायः इति दर्शयन्ति उपमर्दञ्च विद्यया सर्वकर्मोपमर्दञ्च विधीयते विद्यया सर्वेषां कर्मणाम् उपमर्दः विनाशः पूर्णरूपेण नाशः श्रुतिरेव वक्ति क्षीयन्ते चास्य कर्माणि तस्मिन् दृष्टे परावरे परावरस्य तस्य परमपुरुषस्य परमात्मनः दर्शनं साक्षात्कारः भवति चेत् विद्या अधिकता भवति चेत् तस्य निरन्तर अनुसन्धानं भवति चेत् एतदीयानि सर्वाणि कर्माणि अपि नष्टानि भवन्ति इत्येव वदति अतः विद्यायाः कृते अङ्गत्वं नास्ति अपि तु विद्या अङ्गी एव भवति कर्मैव अङ्गं भवति अतः विद्यायाः कर्माङ्गत्वे एतन्न सङ्गच्छते क्षीयन्ते चास्य कर्माणि तस्मिन् दृष्टे परावरे इत्येवं रूपेण अतः एतद् प्रधानं चेत् विद्या प्रधानम् अतः एव एवं रूपेण वक्तुं शक्यते अतः विद्यायाः प्रभावेन कर्मणः उपमर्दः उच्यते अनेनापि विद्यायाः प्राधान्यं वयम् अङ्गित्वं वयम् अवगन्तुं शक्नुमः ऊर्ध्वरेतस्सु च शब्दैः ऊर्ध्वरेताः येषां रेतः ऊर्ध्वगमनाय भवति उत्तरोत्तरगमनाय भवति के ते उत्तमाश्रमिणः सन्यासिनः साधवः यतयः अतः यतिधर्म आश्रमः सः ऊर्ध्वरेताश्रमः इति ऊर्ध्वरेतस्सु आश्रमेषु ब्रह्मविद्या दर्शनात् तत्र तु ब्रह्मविद्या एव भवति उत्तमाश्रमिणां यतीनां कृते कर्म न भवत्येव कर्म परित्यागः एव यदि कर्मैव प्रधानं तर्हि उत्तमाश्रमिणां कृते अपि कर्म विहितं स्यात् एते कर्म कुर्युः विद्या तु तेषां कृते अङ्गम् इति स्यात् एवं नास्ति ते कर्म परिपूर्णरूपेण परित्यज्य यावदपेक्षितं तावदेव उपादाय तथैव भवन्ति खलु केवलम् धर्मः यो वर्तते तदाधारेण विद्यमान अवस्थायां तेषु अग्निहोत्रादिकं कर्म भवति वा उत्तमाश्रमिणः तेषां कृते तु नास्ति गार्हस्थ्यपर्यन्तमेव
आत्मश्राद्धं कृत्वा एते सन्न्यासस्वीकारं कुर्वन्ति चेत् तदनन्तरम् एतेषां कृते केवलं नित्यं कर्म यद्वर्तते तदेव भवति। तदपि अहरहः सन्ध्यां यावज्जीवम् अनुष्ठेयम् इत्येवं रूपेण विहितत्वात् एतेषां कृते गार्हस्थ्यं तु पूर्णमेव अभूत्, नास्त्येव इदानीम्। अतः तदाधारेण विद्यमानम् अग्निहोत्रादिकम् औपासनादिकं लिखितमपि परित्यक्तमेव भवति, गतमेव भवति। यदि कर्मैव प्रधानं तर्हि तदपि कर्म एतस्मिन् आश्रमेपि भवेत्, परन्तु न भवति। तत्र तु केवलं विद्या एव भवति, ब्रह्मविद्या एव भवति, उपासनमेव भवति, निरन्तर अनुसन्धानमेव भवति, ध्यानमेव भवति, तदेव प्रधानरूपेण भवति इत्यभिप्रायः। अग्निहोत्रादिकर्माभावात् न विद्याकर्माङ्गं भवति इति वक्तुं न शक्यते। ते च अत्र आश्रमाः सन्ति एव, ते आश्रमाः ऊर्ध्वरेताश्रमाः सन्ति एव। यतो वैदिके शब्दे तेऽपि दृश्यन्ते, तेऽपि अत्र दृश्यन्ते। किमिति? त्रयो धर्मस्कन्धाः। कः? यज्ञोऽध्ययनं दानं, यज्ञः अध्ययनं दानम् इति धर्मस्कन्धाः त्रयः। तत्र ये चेमे अरण्ये श्रद्धा तप इत्युपासते तेऽर्चिषमभिसम्भवन्ति। ये चेमे अरण्ये श्रद्धा तपः इत्युपासते, श्रद्धा एवञ्च तपः तदेव तेषाम् उपासनं। यज्ञः न भवति तेषां कृते। एतमेव प्रव्राजिनः इत्येवं रूपेण वदन्ति। प्रव्राजिनः एते परिव्राजकाः। एते प्रव्राजिनः लोकमिच्छन्तः प्रव्रजन्ति, परमपुरुषलोकमिच्छन्तः, वैकुण्ठमिच्छन्तः, भगवन्धाम इच्छन्तः एते प्रव्रजन्ति, प्रकर्षेण व्रजन्ति इतस्ततः। एकस्मिन् स्थाने रात्रित्रयादधिकम् एकं क्षणमपि तत्र न निवसन्ति, तथा व्रजन्ति एते। कुत्रापि एतेषां कृते आस्था एव न भवेत्। न पीठे आस्था, न मठे आस्था, न ग्रामे आस्था, न नगरे आस्था, न अन्यस्मिन् कस्मिन् वा पुरुषे आस्था भवेत्। अतः श्रद्धया तपसा एव जीवनं कुर्वन्तः इमे प्रव्राजिनः भवन्ति, प्रव्रजन्ति इत्यादौ यावज्जीवमग्निहोत्रम् इत्यादिका तु श्रुतिः अभिरक्तव्या अस्ति खलु। यावज्जीवमग्निहोत्रं जुहोति इति तत् सत्यं। तत् केषां कृते? विरक्तानां कृते न, अविरक्तानां कृते। के अविरक्ताः? गृहस्थाश्रमादिषु विद्यमानाः अविरक्ताः, तेषां कृते एव तदुच्यते इत्यभिप्रायः। परामर्शं जैमिनिः अचोदनाच्चापवदतिः। त्रयो धर्मस्कन्धाः इत्यादिषु तेषाम् आश्रमाणाम् अचोदनात् अविधानात् उपासनास्तुत्यर्थं परामर्शम्। त्रयो धर्मस्कन्धाः इत्युच्यते, तत्र तु उपासनास्तुत्यर्थं तदुच्यते। उपासना अस्ति खलु, भगवदनुसन्धानं, निरन्तर अनुसन्धानं, तत् स्तुत्यर्थं त्रयो धर्मस्कन्धाः। किं तत्? यज्ञः अध्ययनं दानम् इत्येवं रूपेण। यज्ञः गृहस्थादीनां कृते भवति। श्रद्धा तपः इति तु ये चेमे अरण्ये उपवसन्ति इति आश्रमादिषु ये वर्तन्ते परिव्राजकाः तेषां कृते एव उच्यते। अतः आश्रमाणाम्, अत्र आश्रमः तु नोक्तः। त्रयो धर्मस्कन्धाः इत्युक्तं तत्र कुत्रापि आश्रमस्य वचनं तु नास्ति। गृहस्थाश्रमः यतयः इत्यस्ति वा? नास्ति। अतः अत्र तु आश्रमाणाम् अचोदनात् अविधानात् उपासनास्तुत्यर्थमेव तत्र उच्यते त्रयो धर्मस्कन्धाः इति। किमर्थं न स्यात्? इत्याकारकं परामर्शम् अनुवादं जैमिनिः आचार्यः मन्यते। जैमिनि आचार्यः एवं वदति। त्रयो धर्मस्कन्धाः इत्यत्र तु तत्र
उपासनास्तुत्यर्थमेव तत् प्रोक्तम् इत्येव स्वीकुर्मः, न तु तत्र एतेषां ऊर्ध्वदेहिनां कृते एव, नाम ऊर्ध्वरेतो विशिष्टाः ये वर्तन्ते यतीनां कृते एव तत्र उच्यते इत्येवं रूपेण तु नास्ति खलु इति आचार्यः मन्यते। अपि च अपवदति हि श्रुतिः आश्रमान्तरम्, अपि च अपवदति हि श्रुतिः जैमिनिरचोदनात् यत् अचोदनात् अविधानात् अपवदति हि सूत्रे वर्तते पश्यतु, अपवदति हि श्रुतिः आश्रमान्तरम्, आश्रमान्तरं तत् वक्ति किमिति पश्यतु, श्रुतौ एव वर्तते, वीरः वा एष देवानां योऽग्निमुद्वासयते इत्यादिका अतः न सन्त्येव। यत् तत्र जैमिनेः आचार्यः मन्यते, परन्तु तत्र अग्रे आश्रमान्तरं वर्तते, वीरः वा एष देवानां योऽग्निमुद्वासयते, अग्नेः यः उद्वासनं करोति सः वीरः, नाम अत्यन्तं वीरपुरुषरूपेण विद्यमानः। अग्नि उद्वासनं तु सामान्यं नास्ति, अग्नेः स्वीकारः कृतः, स्वीकारं तु ते विधानरीत्या सामान्यरूपेण कुर्वन्ति, तस्य परित्यागः तु तत्तादृशाः एव कर्तुं शक्नुवन्ति येषां कृते तादृशं धैर्यं वर्तते, तादृशं निग्रहप्राबल्यं वर्तते, तादृशं परमपुरुषनिष्ठादिकम् एवं रूपेण वर्तते, ते एव परित्यक्तुम् अर्हन्ति, सर्वे तु परित्यक्तुं नार्हन्ति। किं वयं नित्यजीवनेऽपि कर्मादिकं परित्यज्य भवितुमर्हामः? न भवामः। ये केचन वीराः वर्तन्ते ते एव परित्यज्यन्ति, अन्ये तु न परित्यक्तुं शक्नुवन्ति। अतः स्पष्टरूपेण तत्र आश्रमान्तरविषये उपपादनं तु अस्त्येव, नास्ति इत्येवं रूपेण अचोदनादित्युक्तं खलु, तत्र चोदना अस्ति एतेषाम् आश्रमान्तराणाम् आन्तरे विद्यमानानां कृते इति इत्यादिका अतः ते न सन्त्येव अत्र इत्यभिप्रायः। अतः ते न सन्त्येव आश्रमान्तरम् इत्येवं रूपेण न सन्ति इत्येवं रूपेण वदन्ति खलु, ते आश्रमान्तर वचनादिकम् ऊर्ध्वरेताः ते तत्तादृशाः न सन्त्येव इत्यर्थः। एवञ्च अनुष्ठेयं बादरायणः साम्यश्रुतेः गृहस्थाश्रमवत् आश्रमान्तरमपि अनुष्ठेयं भगवान् बादरायणः मन्यते। कुतः? तस्यापि तत्साम्यश्रुतेः त्रयो धर्मस्कन्धाः इत्येवमादौ हि सर्वेषाम् आश्रमाणाम् एकरूपं कीर्तनम्। गृहस्थाश्रमवत् अन्य आश्रमादिकमपि अनुष्ठेयमेव, तस्यापि स्वीकारः अस्त्येव इति बादरायणः मन्यते। केवलं स तु त्रयोधर्मस्कन्धाः इत्येवं रूपेण प्रोक्तं, तत्र उत्तमाश्रमिणाम् उपपादनं नास्ति इत्येवं रूपेण अभिवदति। तत्र तु जैमिनिराचार्यः एवं रूपेण अङ्गीकरोति, परन्तु बादरायणः एतत् न मन्यते। कुतः? तस्यापि तत्साम्यश्रुतेः त्रयोधर्मस्कन्धाः इत्युक्तं, तत्र श्रद्धा अध्ययनं यज्ञः अध्ययनं दानम् एतत्त्रयमपि तत्र भवति। तत्तु एतेषां कृते भवति, गृहस्थे वानप्रस्थे एवञ्च ब्रह्मचारिणः। यज्ञः कस्य, अध्ययनं कस्य, दानं कस्य इति वा? न एतत् त्रिषु आश्रमेष्वपि एतद् भवति इत्यर्थः। चतुर्थाश्रमे केवलं श्रद्धातपः भवति। अतः ये अरण्ये अर्चिषम् अभिसम्भवन्ति, ये चेमे प्रव्राजिनो लोकमिच्छन्ति, ये चेमे अरण्ये श्रद्धा तप इत्युपासते ते अर्चिषम् अभिसम्भवन्ति इत्येवं रूपेण तत्र उपपादनमस्ति। अतः इत्यादौ सर्वेषामेव आश्रमाणाम् एकरूपमेव तत्र कीर्तनम् इति बादरायणः तु साम्यसमानरूपेण श्रुतिरस्ति। अतः त्रयोधर्मस्कन्धाः इत्यनेन
सर्वेषामेव आश्रमाणां तत्र ग्रहणं केवलं गृहस्थाश्रमस्य ग्रहणम् अन्येषां तु केवलम् उत्तमाश्रमिणां अत्र ग्रहणं नास्ति इत्यादिरूपेण उपपादनं यत् करोति जैमिनिराचार्यः तदाधारेण अत्र तु बादरायणः अङ्गीकर्तुं सिद्धो नास्ति, तत् अङ्गीकर्तुमपि न शक्यते इत्येवं रूपेण दर्शयति। एवञ्च विधिर्वा धारणवत् वा अवधारणे विधिर्वा विधिरेव इत्यर्थः। कुतः कथं धारणवत् सर्वेषाम् आश्रमाणां विधिरेव अयम्। कुतः धारणवत् यथा अधस्तात् समिधं धारयन् उद्रवेत् उपरि हि देवेभ्यो धारयति इति अनुवादस्वरूपेऽपि उपरि धारणस्य अप्राप्तत्वेन विधिराश्रीयते। एवम् इह आश्रमाणामपि अतः ऊर्ध्वरेतस्वपि विद्यादर्शनात् विद्यातः पुरुषार्थः। एवञ्च विद्या इत्याकारिका समानरूपेण सर्वेषाम् आश्रमाणां कृते विद्यमाना, केवलं विद्या इत्याकारिका ऊर्ध्वरेतसां कृते एव इति तु नास्ति। केचन तु अङ्गीकुर्वन्ति ऊर्ध्वरेतसः एव विद्यावतः वन्तः इति, अतः अन्ये तु विद्यावन्तः न भवन्ति, नाम ब्रह्मविद्याधिकारिणः न भवन्ति इत्येवं रूपेण वदन्ति। परन्तु एतत् बादरायणः नाङ्गीकरोति। विद्यायाः कृते आश्रमचतुष्टये विद्यमानाः अपि सर्वे अधिकारिणः एव, परन्तु एतेषां कृते उत्तमाश्रमिणां कृते तु अग्निः यज्ञः अध्ययनं दानम् इत्यादि अस्ति खलु, तत्र सम्बन्धो नास्ति। कुतः ते उत्तमाश्रमिणः ऊर्ध्वरेताः तत्सर्वं परित्यज्यैव तत्र गच्छन्ति, अतः कर्मसम्बन्धः तेषां कृते नास्ति। अतः स्पष्टयन्ति अत्र सर्वेषाम् आश्रमाणाम् अयं विधिरेव इत्यर्थः। कथं सर्वेषाम् आश्रमाणां कृते अपि विद्या इत्याकारिका विहिता एव। ब्रह्मचारिणां कृते अपि विद्या विहिता, गृहस्थानां कृते अपि वानप्रस्थानां कृते एवम् उत्तमाश्रमिणां कृते अपि विद्या विहिता। केवलं एषा विद्या उत्तमाश्रमिणां कृते एव इति तु नास्ति। आक्षेपः कः? समाधानः आक्षेपः एषः, केवलम् उत्तमाश्रमिणां कृते एव विद्या इति न उत्तमाश्रमिणां कृते एव इति न, सर्वेषां कृते एव विद्या विहिता, नाम विद्या प्रधानरूपेण विहिता इत्यर्थः। नाम ब्रह्मवेद ब्रह्मैव भवति, ब्रह्म उपासीता इत्यत्रापि सर्वत्रापि विधानं केवलम् उत्तमाश्रमिणां कृते इति तु नास्ति। सर्व आश्रमेषु विद्यमानानां कृते साम्यरूपेणैव समानरूपेणैव श्रूयते। साम्यश्रुतेः इत्येव उक्तं पूर्वतनसूत्रेऽपि। समानरूपेण सर्वेषां कृते एव अयमभिप्रायः विधिः इत्यर्थः। केवलम् उत्तमाश्रमिणां कृते एव इति तु नास्ति। किमर्थमिति चेत् ये संसारं पूर्णरूपेण परित्यजन्ति ते एव ब्रह्मविद्यायाः कृते अधिकारिणः, ते एव मुक्ताः भवन्ति, अन्ये मुक्ताः न भवितुमर्हन्ति। जन्म जन्मान्तरे पुनः उत्तमाश्रमम् अङ्गीकृत्य स्वीकृत्यैव ते विद्यायां पूर्णरूपेण रताः भूत्वा मोक्षाधिकारिणो भवन्ति इत्येवं रूपेण ते कथयन्ति। परन्तु वयमेवं न। यः यस्मिन् आश्रमे वर्तते सः तस्मिन् आश्रमे एव भूत्वा विद्यायाः अधिकारी भवितुमर्हति। सः परमपुरुषस्य अनुसन्धानं कर्तुं शक्नोति, भक्तेः अपि कृत अधिकारी भवति। सः अधिकृत अधिकारी भूत्वा परमपुरुषस्य अनुसन्धानं कर्तुम् अर्हति। तस्मिन्नेव आश्रमे स्थित्वा तत्रैव परमपुरुषस्य अनुसन्धानं कुर्वन् मोक्षस्य कृते अधिकारी भवति, नाम विद्यायाः कृते अधिकारी भवति इत्यर्थः। विद्या नास्ति चेत् न भवितुम् अर्हति खलु। तर्हि तदानीं तत्तदाश्रमे विद्यमानम् उक्तं कर्मादिकं प्रधानं नास्ति। किं भवति? तत् कर्मादिकं तु विद्यायाः कृते अङ्गं भवति। कथमङ्गं भवति इति चेत् यदा सः स्व आश्रमे विद्यमानम् उक्तं विहितं यत् कर्म वर्तते तत् कर्म फलाभिसन्धिरहितं सत्
परमपुरुषप्राप्तिसाधनरूपेणैव अनुतिष्ठति तदानीं तत्कर्म तत्कृते अपि अङ्गं भवति। एवञ्च एषः अनुतिष्ठति तदानीं तु विद्यायाः कृते एव कर्म इत्याकारकम् अङ्गं भवति। तत्तदाश्रमे विहितमपि कर्म अङ्गं भवति इत्यर्थः। अतः अत्र स्पष्टयति विधिर्वा विधिरेव इत्यर्थः। यत् सर्वेषाम् आश्रमाणां कृते विद्यायाः विधिः, ब्रह्मविद्यायाः विधिः, केवलम् उत्तमाश्रमिणां कृते एव विधिः इति न। कथं धारणवत् यथा अधस्तात् समिधं धारयन् उद्रवेत् उपरि हि देवेभ्यो धारयति इति अनुवादस्वरूपेऽपि उपरिधारणस्य नाम समिधं धारयन् समिध धारणं कृत्वा उद्रवेत् इति यज्ञे एकं कर्म इति अङ्गीकुर्वन्तु। तत्र उपरि देवेभ्यः धारयति, तत् समिधः धारणम् उपरि धारयति, अधस्तात् एवञ्च उपरिष्ठात् इति उभयता अस्ति। तत्र उपरिधारणस्य अनुवादस्वरूपेऽपि अनुवादः यत्र भवति तत्र उपरिधारणं न प्राप्तं न उक्तं, तथापि तस्य धारणं पूर्वम् उक्तं खलु, तदाधारेण साम्यश्रुतेः स्वीक्रियते। एवं रूपेण ब्रह्मविद्यायाः विधानं तत्र विहितं तद्विहितं सर्व आश्रमेषु विद्यमानानां कृते समानरूपेणैव आद्रियते उपादीयते विधिः आश्रीयते इत्यर्थः। अतः एवं इह आश्रमाणामपि सर्वत्रापि आश्रयणम् इत्यर्थः। अतः ऊर्ध्वरेतस्वपि विद्यादर्शनात्, अतः ऊर्ध्वरेतस्सु अपि विद्या तु अस्त्येव, अतः विद्यातः एव एतेषां कृतेपि फलप्राप्तिः नाम ब्रह्मप्राप्तिः। ऊर्ध्वरेतसां कृते अपि विद्यातः एव ब्रह्मप्राप्तिः, आश्रमान्तरे नाम गृहस्थाद्याश्रमेषु विद्यमानानां कृते अपि विद्यातः एव ब्रह्मप्राप्तिः। एवञ्च कर्म इत्याकारकं यद्यपि ऊर्ध्वरेतसां कृते नास्त्येव तथापि तत् अङ्गमेव भवति, अङ्गी तु न भवति। एवञ्च गृहस्थाद्याश्रमेषु विद्यमानानां कृते यत् कर्म विहितं वर्तते तदपि विद्यायाः कृते एव अङ्गं भवति। नाम कर्माङ्गकविद्यया एव ब्रह्मप्राप्तिः, विद्याङ्गकर्मणा न ब्रह्मप्राप्तिः इत्यभिप्रायः। अतः विद्या एव साधनं ब्रह्म भवति ब्रह्मप्राप्तौ, न तु कर्म इत्यभिप्रायः इति तत्तादृशम् अर्थतत्त्वं साधयितुं एतावत् सूत्रद्वारा उपपादनं कृतम् इति पुरुषार्थाधिकरणम्। आहत्य 20 सूत्राणि वा? पुरुषार्थोऽतः शब्दादिति बादरायणः शेषत्वात् पुरुषार्थवादो यथान्येष्विति जैमिनिः आचारदर्शनात् तच्छ्रुतेः समन्वारम्भणात् तद्वतो विधानान् नियमात् अधिकोपदेशात् बादरायणस्यैवं तद्दर्शनात् तुल्यं तु दर्शनात् असार्वत्रिकी विभागश्चतवत् अध्ययनमात्रवतः नाविशेषात् स्तुतयेनुमतिर्वा कामकारेण चैके उपमर्दं च ऊर्ध्वरेतस्तु च शब्दे हि परामर्शं जैमिनि रचोदनाच्चापवदतिः अनुष्ठेयं बादरायणः साम्यश्रुतेः विधिर्वाधारणवत् इति 20 सूत्रात्मकम् इदं पुरुषार्थाधिकरणं सम्पूर्णम्। तदग्रे स्तुतिमात्राधिकरणम्।